प्रिय प्रेक्षकाः, अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः 7मः श्लोकः वयं चर्चां कुर्मः। आदौ अहं श्लोकं पठामि। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यत्श्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्थेऽहं शाधि मां त्वां प्रपन्नम्। श्लोकस्य अस्य पदच्छेदः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यद् श्रेयः स्यात् निश्चितं ब्रूहि तद् मे शिष्यः ते अहं शाधि मां त्वां प्रपन्नम्। अनन्तरं श्लोकस्य अस्य अन्वयः। कार्पण्यदोषोपगतः स्वभावः धर्मसम्मूढचेताः अहं त्वां पृच्छामि यद् मे श्रेयः स्यात् तद् निश्चितं ब्रूहि अहं ते शिष्यः त्वां प्रपन्नं मां शाधि। अथ श्लोकस्य अस्य सारांशश्च। अस्थाने अपात्रे च दोषान् बाधयन् स्वभावे परिवर्तनं सञ्जातः कर्मज्ञाने चञ्चलमनोयुक्तश्च अहं भवन्तं पृच्छामि। मद्विषये कः श्रेयस्करः सः विषयः माम् उपदिशतु। अहं भवशिष्यः भवामि। शरणागतं मां यथाविधि भवान् उपदिशतु। धन्यवादः।